ఎవరైతే ప్రాతకాలంలో లేచి ఈ స్తోత్రాన్ని చదువుతారో వాళ్ళకి యక్షరాక్షస పిచాస భయం ఉండదు సత్పాదుల భయం ఉండదు శత్రు భయం ఉండదు రాజభయం ఉండదు వివాదంలో వాళ్ళు ఉంటే ఈ స్తోత్ర పఠనం వల్ల జయం కలుగుతుంది బంధింపబడిన వారు బంధనం నుంచి విముక్తి పడతారు అలాగే కష్టాల నుండి దొంగల బెడద నుంచి బయటపడతారు యుద్ధాల్లో విజయం సాధిస్తారు స్వచ్ఛమైన ఐశ్వర్యాన్ని పొందుతారు ఆరోగ్యంతో బలంతో నూరేళ్లు సుఖంగా జీవిస్తారు యా ఇది దుర్గాదేవి अस्य श्रीश्री दुर्गास्तोत्र महामन्त्रस्य बदरी नारायण ऋषिः अनुष्टुपचन्दः श्री, श्री अनुष्टु दुर्गाख्या योगदेवी देवता मम सर्वाभीष्ट सिद्ध्यर्थे जपे विनियोगः ॐ ह्रीं दुं दुर्गायै नमः नमस्ते सिद्धसेनानि आर्ये मन्दरवासिनी कुमारी काली कपाली कपिले कृष्णपिलगळे भद्रकाली नमस्तुभ्यम् महाकाली नमोऽस्तु ते चण्डी चण्डे नमस्तुभ्यो तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये सिखि पिञ्च नानाभरणाभूषिते अट्टशूलप्रहारणे खड्गखेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे दगोपकुलोद्भवे महिषाश्रुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तूरणप्रिये उमे शाकाम्बरीश्वेते कृष्णे कैटभनासिनी हिरण्याक्षि विरूपाक्षि सधुम्राक्षी नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसे जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं विद्या विद्यानाम् महानिद्रा च देहिना स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारा स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता तथा वेदान्त उच्यते कान्तारभयद्दुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीं श्रीस्तदैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्दृतिर्दीप्ति चन्द्रादित्याविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्ष्यसे सिद्धचारणैः सि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वप्रसादाद्रणाजिरे नमस्ते शरण्ये शिवे सानुकल्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविं दे नमस्ते जगत्तारिणी त्राहि दुर्गे नमस्ते जगत्तारिणी दुर्गे

महाभयविनाशिनी दुःखचोदिनी रक्षादायिनी रोक्षप्रदायिनी జగత్ కళ్యాణిణి మహిషాసురమర్దిని సర్వశక్తిస్వూపిణి మహిషార్దిని త్రిభువనమోహిని త్రిశూలధారిణీ నీ ఆదిమాత శ్రీదేవిని మంత్రశక్తి కరురందరినీ కాపాడే మహిషామద్దిని జగత్కళ్యాణకారిణీ మహిషాసురమద్దిని సర్వశక్తిస్వూపిణీ మహిషాసురమద్దిని सिंघ निं भने संभ महिषासुर मर्दिनी सिंघ निं भने संभ महिषासुर मर्दिनी